हरिओम तत्सत। आज हम लोग पहले अध्याय के 9वें श्लोक का पाठ करेंगे। हम एक बार बोलेंगे, आप हमारे बाद में 3 बार दोहराइएगा। अन्ये च अन्ये च अन्ये च अन्ये च बहवः शूरा बहवः शूरा बहवः शूरा बहवः शूरा अन्ये च बहवः शूरा अन्ये च बहवः शूरा अन्ये च बहवः शूरा अन्ये च बहवः शूरा मदर्थे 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 त्यक्त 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 जीविताः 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 मदर्थे त्यक्त जीविताः मदर्थे त्यक्त जीविताः मदर्थे त्यक्त जीविताः मदर्थे त्यक्त जीविताः अन्ये च बहवः शूरा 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 मदर्थे त्यक्त जीविताः नाना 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 शस्त्र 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 प्रहरणाः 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 नाना शस्त्र प्रहरणाः नाना शस्त्र प्रहरणाः नाना शस्त्र प्रहरणाः नाना शस्त्र प्रहरणाः सर्वे युद्ध सर्वे युद्ध सर्वे युद्ध सर्वे युद्ध विशारदाः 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 सर्वे युद्ध विशारदाः सर्वे युद्ध विशारदाः सर्वे युद्ध विशारदाः सर्वे युद्ध विशारदाः नाना शस्त्र प्रहरणाः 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 सर्वे युद्ध विशारदाः अन्ये च बहवः शूरा मदर्थे त्यक्त जीविताः नाना शस्त्र प्रहरणाः सर्वे युद्ध विशारदाः अन्ये च बहवः शूरा मदर्थे त्यक्त जीविताः नाना शस्त्र प्रहरणाः सर्वे युद्ध विशारदाः अन्ये च बहवः शूरा मदर्थे त्यक्त जीविताः नाना शस्त्र प्रहरणाः सर्वे युद्ध विशारदाः अन्ये च बहवः शूरा मदर्थे त्यक्त जीविताः नाना शस्त्र प्रहरणाः सर्वे युद्ध विशारदाः। अब बिना देखे ये श्लोक पढ़कर सुनाइए। अन्ये च बहवः शूरा मदर्थे त्यक्त जीविताः नाना शस्त्र प्रहरणाः सर्वे युद्ध विशारदाः। हरिओम तत्सत।